अम्बा सा उमा पार्वती काली हैमवती शिवात्रिनयनी काचायनी भैरवी सावित्री नवयवना सुभकरे। प्रदा। चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी देवता त्रिभुवनी आनन्दसन्धायिनी वाणीपल्लवपाणि वेडुमुरलिगानप्रिया लोलिनी उडुराज वदना उडुराजबिम्बवदना धूम्राक्षसंहारिणि परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कणधरी केजूरहारावळी जाजीपङ्कज वैजयन्तिलहरी ग्रैवयवैराजितां वीणा वेणुविनोदमण्डितकर वीरासरे संस्थिता परदेवता भगवती श्रीराजराजेश्वरी अम्बारौद्रिणी भद्रकाळी बगडा ज्वालामुखी वैष्णवी ब्रह्माणि त्रिपुरान्तकी सुरसुता दे दीप्यमानोज्ज्वला चामुण्डाश्रितरक्षपोषजननी दाक्षायणी पल्लवी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलाधनुकुसाङ्कुशधरी अध्येन्दुबिम्बाधरी वाराही मधुकैटभप्रशमने वाणीरमासेविता मल्लाजासुरमूकदै च दमनी माहेश्वरी अम्बिका चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी आर्याविसंशोभित गायत्री प्रणवाक्षरामृतरसपूर्णानुसन्धिकृत विनुत सुरार्चितपदा उद्दण्डदयि चिद्रूपी परदेवता भगवती श्रीराजराजेश्वर्ये अम्बा शाश्वदागमादिविनुत आर्या महादेवता या जननी या वै जगन्मोहिनी या पञ्चप्रणवादि रेफजननी या चित्कलामालिनी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजिरनिशम् अम्बाष्टकं यः पठेत् अम्बालोककटाक्षभीक्ष ललिताश्वर्यमव्याहत अम्बापावनमन्त्रराजपठनाद्यन्तेन मोक्षप्रदा छिद्रूपी परदेवता भगवती श्रीराजराजेशर